ओम अस्य श्रीचतुरक्षरी लक्ष्मीमहामन्त्रस्य भृगुऋषिः निसृच्छन्दः श्रीलक्ष्मीर्देवता मम सर्वाभीष्टसिद्ध्यर्थे जपे विनियोगः ऋष्यादिन्यासः ओं भृगुऋषे नमः शिरसि निसृच्छन्दे निसृच्छन्दसे नमः मुखे श्रीलक्ष्मीदेवताय नमः हृदि विनियोगाय नमः सर्वाङ्गे करन्यासः ओं श्राङ्गुष्टाभ्यां नमः ओं श्रीं तर्जनीभ्यां नमः ओं श्रीं मध्यमाभ्यां नमः ओं श्रीं अनामिकाभ्यां नमः ओं श्रीं कनिष्ठिकाभ्यां नमः ओं श्रः करतलकरपृष्ठाभ्यां नमः हृदयादिन्यासः हृदयादिषडङ्गन्यासः ओं श्राङ्गिनाज्ञानाय हृदयाय नमः ओं श्रीं ऐश्वर्याय शिरसे स्वाहा ओं श्रीं शक्ते शिखाय बहुषटम् ओं श्रीं बलाय कवचाय हुं ओं श्रीं तेजसे नेत्राभ्यां बहुषटम् ओं श्रः वीर्याय अस्त्राय फटम् ओं ध्यानम् ओं माणिक्यप्रतिमप्रभां हिमनिभैस्तुङ्गैर्गश्चतुर्भिगजैः हस्तग्राहीतरत्नकुभसि गुवलसि गुभसलीलै राशिचमानं मुदा हस्ताब्जैर्वरदानमम्बुज जुगाभीतिर्दधानं हरेः कान्त्यकाङ्क्षितं काङ्क्षितपारिजातलतिकां वन्दे सरोजासनम् ओं मूलमन्त्रम् ऐं श्रीं ह्रीं क्लीं बीजमन्त्र क्रमपरिवर्तनरे ऐं ह्रीं श्रीं क्लीं